नमस्कारः। दशमकक्ष्यायाः मणिका संस्कृताभ्यासपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं चतुर्थाभ्यासस्य ज-भागं पठामः। अस्मिन् भागे वयं टाप् इति प्रत्ययं पठामः। टाप् प्रत्ययस्य प्रयोगः स्त्रीलिङ्गशब्दानां निर्माणार्थं भवति। टाप् प्रत्ययस्य आ इति अवशिष्यते, यथा बाला इति। अत्र बालशब्दः अस्ति। टाप् प्रत्ययस्य योजनेन बाला इति आकारान्तस्त्रीलिङ्गशब्दः भवति। अधुना एतानि वाक्यानि पठामः। बालः बाला च उदयन्तं भास्करं नमतः। आचार्यः आचार्या च वृक्षान् आरोपयतः। शिष्यः शिष्या च लताः जलेन सिञ्चतः। गायकः गायिका च प्रकृतिगीतं गायतः। अहो, अत्र शोभना प्रकृतिः, शोभनः च उत्सवः। एतेषु वाक्येषु भिन्नवर्णेन लिखितानि पदानि कानि? एतेषु वाक्येषु भिन्नवर्णेन लिखितानि पदानि एतानि सन्ति: बाला, आचार्या, शिष्या, गायिका, शोभना चेति। किं भवन्तः जानन्ति? बाला, आचार्या, शिष्या, गायिका, शोभना इत्येतेषु पदेषु लिङ्गदृष्ट्या किं वैशिष्ट्यं वर्तते? पश्यन्तु, बाला, आचार्या, शिष्या, गायिका, शोभना इत्येतानि सर्वाणि पदानि स्त्रीलिङ्गे प्रयुक्तानि सन्ति। एतेषां पदानाम् अन्ते किं पदं दृश्यते? एतेषां पदानाम् अन्ते आ इति पदं दृश्यते। एतत् आ इति पदं कस्य प्रत्ययस्य वर्तते? एतत् आ इति पदं टाप् प्रत्ययस्य वर्तते। टाप् प्रत्ययस्य टकारस्य पकारस्य च लोपः भवति। अतः आ इति पदम् अवशिष्टं भवति। टाप् प्रत्ययः स्त्रीप्रत्ययः अस्ति। टाप् प्रत्ययस्य कीदृशैः शब्दैः सह योजनं क्रियते? स्त्रीलिङ्गशब्दानां निर्माणार्थम् अकारान्तपुल्लिङ्गशब्दैः सह टाप् प्रत्ययः योज्यते। टाप् प्रत्यये तु केवलम् आ एव अवशिष्यते। यथा बाला इति शब्दः अकारान्तः पुल्लिङ्गः वर्तते। बाला इति शब्देन सह टाप् इति प्रत्ययस्य योजनेन बाला इति स्त्रीलिङ्गरूपं भवति। टाप् प्रत्ययान्तस्त्रीलिङ्गशब्दानां रूपाणि लताशब्दवत् भवन्ति। एवमेव आचार्या, शिष्या, गायिका, शोभना इत्येतेषु पदेषु अपि टाप् प्रत्ययः वर्तते। अधुना वयं बाला, आचार्या, शिष्या, गायिका, शोभना इत्येषां पदानां परिचयं प्राप्नुमः। अत्र एका तालिका वर्तते। अस्यां तालिकायां प्रथमे कोष्ठके पदानि, द्वितीये कोष्ठके मूलशब्दाः, तृतीये कोष्ठके प्रत्ययः, चतुर्थे कोष्ठके निर्मितशब्दाः, पञ्चमे कोष्ठके विभक्तिः, षष्ठे कोष्ठके वचनं च प्रदत्तम् अस्ति। प्रथमं पदं वर्तते बाला इति। अत्र मूलशब्दः अकारान्तः बाला इति शब्दः वर्तते। अस्मिन् शब्दे टाप् प्रत्ययः वर्तते। टाप् इति प्रत्ययस्य योजनेन निर्मितशब्दः भवति बाला इति। बाला इत्यस्मिन् शब्दे प्रथमा विभक्तिः एकवचनं च वर्तते। द्वितीयं पदं वर्तते आचार्या इति। अत्र मूलशब्दः आचार्य इति।
अस्मिन् शब्दे प्रत्ययः वर्तते टाप् इति। टाप् प्रत्ययस्य योजनेन निर्मितशब्दः भवति आचार्या इति। आचार्या इति पदे प्रथमा विभक्तिः एकवचनं च वर्तते। तृतीयं पदं वर्तते शिष्या इति। अत्र मूलशब्दः कः वर्तते? अत्र मूलशब्दः शिष्य इति वर्तते। शिष्य इति शब्दे टाप् प्रत्ययस्य योजनेन कः शब्दः निर्मितः भवति? टाप् प्रत्यययोजनेन शिष्या इति शब्दः निर्मितः भवति। शिष्या इति पदे प्रथमा विभक्तिः एकवचनं च वर्तते। चतुर्थं पदं वर्तते गायिका इति। अत्र मूलशब्दः कः वर्तते? अत्र मूलशब्दः गायक इति वर्तते। गायकशब्दे टाप् प्रत्यययोजनेन कः शब्दः निर्मितः भवति? गायकशब्दे टाप् प्रत्यययोजनेन गायिका इति शब्दः निर्मितः भवति। गायिका शब्दे प्रथमा विभक्तिः एकवचनं च वर्तते। पञ्चमं पदं वर्तते शोभना इति। शोभना इति पदे मूलशब्दः कः वर्तते? शोभना इति पदे मूलशब्दः शोभन इति वर्तते। शोभन इति पदे टाप् प्रत्यययोजनेन कः शब्दः निर्मितः भवति? शोभन इति पदे टाप् प्रत्यययोजनेन शोभना इति पदं निर्मितं भवति। शोभना इति पदे प्रथमा विभक्तिः एकवचनं च वर्तते। उपर्युक्ततालिकां पठित्वा अस्माभिः ज्ञातं यत् टाप् स्त्रीप्रत्ययः अस्ति। प्रयोगे तु आ एव अवशिष्यते। टाप् प्रत्ययः स्त्रीलिङ्गशब्दनिर्माणाय अकारान्तपुल्लिङ्गशब्दैः सह प्रयुज्यते। यथा बाला टाप् बाला इति। अक भागान्तशब्देषु कवर्णात् पूर्वम् अकारस्थाने इ भवति। यथा गायक टाप् गायिका इति। टाप् प्रत्ययान्तशब्दानां रूपाणि लतावत् भवन्ति। अधुना उदाहरणम् अनुसृत्य स्त्रीलिङ्गशब्दान् रचयामः। यथा अज इति शब्दः टाप् इति प्रत्ययः। अनयोः मेलनेन अजा इति शब्दस्य निर्माणं भवति। एवमेव अन्येषां शब्दानाम् अपि निर्माणं भवति। मित्राणि, सर्वदा एतत् स्मरन्तु, टाप् इति प्रत्ययस्य आ एव अवशिष्यते इति। एडका टाप् एडका। अश्व टाप् अश्वा। कोकिल टाप् कोकिला। चटक टाप् चटका। छात्र टाप् छात्रा। प्रिय टाप् प्रिया। बालक टाप् बालिका। अत्र ककारात् पूर्वम् अकारस्य स्थाने इ इति भवति। एवमेव अन्येषु अपि अस्ति। यथा सेवक टाप् सेविका। गायक टाप् गायिका। मूषक टाप् मूषिका। अधुना अधोलिखितेषु वाक्येषु निर्दिष्टशब्दैः सह टाप् प्रत्ययं प्रयुज्य वाक्यानि पूरयामः। अत्र साहाय्यार्थं मूलशब्दः टाप् प्रत्ययः च प्रदत्तः अस्ति। अनयोः मेलनेन यत् पदं निर्मीयते तत् पदं रिक्तस्थाने पूरयामः। यथा प्रभा पठने प्रवीणा अस्ति। अत्र मूलशब्दः प्रवीण इति अकारान्तः शब्दः अस्ति। टाप् प्रत्यययोजनेन प्रवीणा इति स्त्रीलिङ्गशब्दः भवति। अतः प्रवीणा इति शब्दः रिक्तस्थाने पूरितः अस्ति। एवमेव एतेषु वाक्येषु अपि पूरणीयम्। प्रथमं वाक्यं वर्तते
अस्याः दीपिका अस्ति। अत्र मूलशब्दः वर्तते अनुज इति। टाप् प्रत्यययोजनेन स्त्रीलिङ्गपदं भवति अनुजा। अतः रिक्तस्थाने अनुजा इति स्त्रीलिङ्गशब्दं पूरयामः। अधुना वाक्यं भवति अस्याः अनुजा दीपिका अस्ति। द्वितीयं वाक्यं वर्तते दीपिका क्रीडायाम् अस्ति। अत्र मूलशब्दः वर्तते कुशल इति। कुशलपदे टाप् प्रत्यययोजनेन किं पदं भवति? कुशलपदे टाप् प्रत्यययोजनेन पदं भवति कुशला। अतः रिक्तस्थाने कुशला इति पदं पूरयामः। अधुना वाक्यं भवति दीपिका क्रीडायां कुशला अस्ति। तृतीयं वाक्यं वर्तते प्रभा दीपिकयोः माता अस्ति। चिकित्सक इति पदे टाप् प्रत्यययोजनेन किं पदं भवति? चिकित्सक इति पदे टाप् प्रत्यययोजनेन पदं भवति चिकित्सिका इति। अतः रिक्तस्थाने चिकित्सिका इति पदं पूरयामः। अधुना वाक्यं भवति प्रभा दीपिकयोः माता चिकित्सिका अस्ति। चतुर्थं वाक्यं वर्तते सा समाजस्य अपि अस्ति। सेवक इति पदस्य स्त्रीलिङ्गपदं किं भवति? सेवक इति पदस्य स्त्रीलिङ्गपदं भवति सेविका इति। अतः रिक्तस्थाने सेविका इति पदं पूरयामः। अधुना वाक्यं भवति सा समाजस्य सेविका अपि अस्ति। अन्तिमं वाक्यं वर्तते सा तु स्वभावेन अतीव अस्ति। सरलशब्दस्य स्त्रीलिङ्गपदं किं वर्तते? सरलशब्दस्य स्त्रीलिङ्गपदं भवति सरला इति। अतः रिक्तस्थाने सरला इति पदं पूरयामः। अधुना वाक्यं भवति सा तु स्वभावेन अतीव सरला इति। अधुना अधोलिखितेषु वाक्येषु भिन्नवर्णपदानां मूलशब्दं प्रत्ययञ्च पृथक्कृत्य लिखामः। यथा आगता पर्वसु प्रिया दीपावलिः। अस्मिन् वाक्ये प्रिया इति पदं भिन्नवर्णेन लिखितम् अस्ति। अस्मिन् पदे मूलशब्दः प्रिया, प्रत्ययः च टाप् इति वर्तते। एवमेव एतेषु वाक्येषु अपि साधनीयम्। अत्र प्रथमं वाक्यं वर्तते विपणीनां शोभा अनुपमा भविष्यति। अनुपमा इति पदे मूलशब्दः प्रत्ययः च कः वर्तते? अनुपमा इति पदे मूलशब्दः अनुपमा, प्रत्ययः च टाप् इति वर्तते। द्वितीयं वाक्यं वर्तते रात्रिः दीपानां प्रकाशेन उज्ज्वला भविष्यति। उज्ज्वला इति पदे मूलशब्दः प्रत्ययः च कः वर्तते? उज्ज्वला इति पदे मूलशब्दः उज्ज्वला, प्रत्ययः च टाप् इति वर्तते। तृतीयं वाक्यं वर्तते पूजनेन प्रसन्ना लक्ष्मीः कृपां करिष्यति। प्रसन्ना इति पदे मूलशब्दः प्रत्ययः च कः वर्तते? प्रसन्ना इति पदे मूलशब्दः प्रसन्ना, प्रत्ययः च टाप् इति वर्तते। चतुर्थं वाक्यं वर्तते भवतु शुभदा दीपावलिः इति परस्परं कामयन्ते जनाः। शुभदा इति पदे मूलशब्दः प्रत्ययः च कः वर्तते? शुभदा इति पदे मूलशब्दः शुभदा, प्रत्ययः च टाप् इति वर्तते। अन्तिमं वाक्यं वर्तते धन्या इयं दीपावलिः प्रकाशपुञ्जा। धन्या इति पदे मूलशब्दः प्रत्ययः च कः वर्तते? धन्या इति पदे मूलशब्दः
धन्य प्रत्ययः च टाप् इति वर्तते। अधुना अधोलिखितेषु वाक्येषु टाप् प्रत्ययान्तानि पदानि चित्वा समक्षं मञ्जूषायां लिखामः। एतानि वाक्यानि पठामः। अमृतजला इयं गङ्गा पवित्रा। कथं नु एतस्याः शोभा विचित्रा। सवेगं वहन्ती खलु शोभमाना। वन्द्या सदा सा भुवि राजमाना। भक्तैः सदा तु चिरं सेवमाना। भागीरथी भवतु मे पूर्णकामा। इत्येतानि वाक्यानि सन्ति। अधुना एतेषु वाक्येषु टाप् प्रत्ययान्तानि पदानि चित्वा मञ्जूषायां लिखामः। प्रथमे वाक्ये त्रीणि पदानि टाप् प्रत्ययान्तानि सन्ति। अमृतजला, गङ्गा, पवित्रा इति। द्वितीये वाक्ये कति पदानि टाप् प्रत्ययान्तानि सन्ति? द्वितीये वाक्ये शोभा, विचित्रा च द्वे पदे टाप् प्रत्यययुक्ते स्तः। तृतीये वाक्ये कति पदानि टाप् प्रत्ययान्तानि सन्ति? तृतीये वाक्ये शोभमाना इति एकं पदं टाप् प्रत्ययान्तम् अस्ति। चतुर्थे वाक्ये वन्द्या, राजमाना इति द्वे पदे टाप् प्रत्यययुक्ते स्तः। पञ्चमे वाक्ये सेवमाना इति एकं पदं टाप् प्रत्ययान्तम् अस्ति। षष्ठे वाक्ये कति पदानि टाप् प्रत्ययान्तानि सन्ति? षष्ठे वाक्ये पूर्णकामा इति एकं पदं टाप् प्रत्ययान्तम् अस्ति। मित्राणि, अस्मिन् पाठे अस्माभिः अधीतं यत् टाप् स्त्रीप्रत्ययः अस्ति। टाप् प्रत्ययस्य आ एव अवशिष्यते। टाप् प्रत्ययः स्त्रीलिङ्गशब्दनिर्माणाय अकारान्तपुल्लिङ्गशब्दैः सह प्रयुज्यते। यथा बाल, टाप्, बाला इति। अकभागान्तशब्देषु कवर्णात् पूर्वम् अकारस्य स्थाने इ भवति। यथा गायक, गायिका इति। टाप् प्रत्ययान्तशब्दानां रूपाणि लतावत् भवन्ति इति। एवम् अनेन सह चतुर्थाभ्यासस्य ज-भागः समाप्तः भवति। अग्रिमे भागे पुनः मिलामः। धन्यवादः।